गुरुभ्यो नमः श्रीमद्भगवद्गीता पदमूडव अध्यायं क्षेत्रक्षेत्रज्ञविभागयोगम् श्लोकम् प्रकृतिं पुरुषं चैव विध्यनादिकारां च गुणांश्चैव विद्धिप्रकृतिसम्भवान् ప్రకృతి అనగా భౌతిక ప్రకృతి మరియు పురుషుడు అనగా ఆత్మ ఈ రెండు కూడా అనాది అయినవి శరీరములోని అన్ని మార్పులు ప్రకృతి త్రిగుడములు కూడా భౌతిక శక్తిచే సంభవిస్తున్నాయని తెలుసుకొను प्रकृतिं पुरुषं चैव विध्यनादि विद्यनादि उभावपि उभावपि विद्यनादि उभावपि विध्यनादि उभावपि प्रकृतिं पुरुषं चैव विद्यनादि उभावपि प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारांश्च विकारांश्च गुणांश्चैव गुणांश्चैव विकारांश्च गुणांश्चैव विकारांश्च गुणांश्चैव विद्धि विद्धि प्रकृतिसम्भवान् विद्धि म्भवान् विद्धिप्रकृतिसम्भवान् विद्धिप्रकृतिसम्भवान् विकारांश्च गुणांश्चैव विद्धिप्रकृतिसंभवान् विकारांश्च गुणांश्चैव विद्धिप्रकृतिसम्भवान् प्रकृतिं प्रकृतिं पुरुषं पुरुषं चैव चैव प्रकृतिं पुरुषं चैव प्रकृतिं पुरुषं चैव विध्यनादि विद्यनादि उभावपि उभावपि विध्यनादि उभावपि विध्यनादि उभावपि प्रकृतिं पुरुषं चैव विद्यनादि उभावपि प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारांश्च विकारांश्च गुणांश्चैव गुणांश्चैव विकारांश्च गुणांश्चैव विकारांश्च गुणांश्चैव विद्धि विद्धि प्रकृतिसम्भवान् म्भवान् विद्धिप्रकृतिसम्भवान् विद्धिप्रकृतिसम्भवान् विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् विकारांश्च गुणांश्चैव विद्धिप्रकृतिसम्भवान् प्रकृतिं पुरुषं चैव प्रकृतिं पुरुषं चैव उभावपि विद्यनादि उभावपि विकारांश्च गुणांश्चैव विकारांश्च गुणांश्चैव विद्धिप्रकृतिसंभवान् विद्धिप्रकृतिसम्भवान् प्रकृतिं पुरुषं चैव प्रकृतिं पुरुषं चैव विध्यनादि उभावपि विध्यनादि उभावपि विकारांश्च गुणांश्चैव विकारांश्च गुणांश्चैव विद्धिप्रकृतिसम्भवान् विद्धिप्रकृतिसम्भवान् प्रकृतिं पुरुषं चैव विद्यनादि उभावपि प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धिप्रकृतिसम्भवान् विकारांश्च गुणांश्चैव विद्धिप्रकृतिसम्भवान् प्रकृतिं पुरुषं चैव विद्यनादि उभावपि प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धिप्रकृतिसम्भवान् विकारांश्च गुणांश्चैव विद्धिप्रकृतिसम्भवान् पुरुषं चैव विध्युभावपि विकारांश्च गुणांश्चैव विद्धिप्रकृतिसम्भवान् प्रकृतिं पुरुषं चैव विध्यनादिभावपि विकारांश्च गुणांश्चैव विद्धिप्रकृतिसम्भवान् प्रकृतिं पुरुषं चैव विध्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धिप्रकृतिसम्भवान् प्रकृतिं पुरुषं चैव विध्यनादिभावपि विकारांश्च गुणांश्चैव विद्धिप्रकृतिसम्भवान् प्रकृतिं पुरुषं चैव विद्यनादि उभावपि प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् प्रकृतिं पुरुषं चैव विद्यनादि उभावपि प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसंभवान् विकारांश्च गुणांश्चैव विद्धिप्रकृतिसम्भवान् प्रकृतिं पुरुषं चैव विद्यनादि उभावपि प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् विकारांश्च गुणांश्चैव विद्धिप्रकृतिसम्भवान्

प्रकृतिम् पुरुषम् चैव विध्यनादि उभावपि विकारांश गुणांश्चैव विद्धि प्रकृतिसम्भवान् सर्वम् श्रीकृष्णार्पणमस्तु